Chapter 4, Sloka 32. Evam bahuvidha yajnaha, evam bahuvidha yajnaha, evam bahuvidha yajnaha, vitata brahmano mukhe, vitata brahmano mukhe, vitata brahmano mukhe, evam bahuvidha yajnaha, vitata brahmano mukhe, एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे, एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे, एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे, एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान्, कर्मजान् विद्धितान् सर्वान्, कर्मजान् विद्धितान् सर्वान्, एवं ज्ञात्वा विमोक्ष्यसे, एवं ज्ञात्वा विमोक्ष्यसे, एवं ज्ञात्वा विमोक्ष्यसे। कर्मजान् विद्धितान् सर्वान्, एवं ज्ञात्वा विमोक्ष्यसे, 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 कर्मजान् विद्धितान् सर्वान्, एवं ज्ञात्वा विमोक्ष्यसे। एवं बहुविधा यज्ञाः वितथा ब्रह्मणो मुखे, कर्मजान् विद्धितान् सर्वान्, एवं ज्ञात्वा विमोक्ष्यसे। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.